श्रीरङ्गनाथपादुकासहस्रं पद्धति 21 बिम्बप्रतिबिम्बपद्धतिः अनुष्टुप् शौरे शुद्धान्तनारीणां विहारमणिदर्पणं प्रसत्तेरिव संस्थानं पदत्राणमुपास्महे। वसन्तमालिका कमलापतिपादुके कदाचिद्विहगेन्द्रस्त्वयि बिम्बितो बिभाति सविलासगतेऽपि रङ्गभर्तुर्निजमात्मानमिवोपधातु कामः। मणिपङ्क्तिषु ते दिशामधीशाः प्रतिबिम्बानि निजानि वीक्षमाणाः अभयन्ति मुकुन्दपादुके त्वामधिकारान्तरसृष्टिशङ्कयेव। मणिमौलिशतेन बिम्बितेन प्रणतानां परितः सुरासुराणां मुरभिन्मणिपादुके महिम्ना युगपस्तेषु समर्पितेव भासि। उपनीतमुपायनं सुरेन्द्रैः प्रतिबिम्बचलदस्त्वयि प्रविष्टं स्वयमेव किल प्रसादभूम्ना प्रतिगृह्णासि मुकुन्दपादुके त्वम्। वसन्ततिलकं रङ्गेश्वरस्य नवपल्लवलोभनीयौ पादौ कथन्नु कठिना स्वयमुद्वहेयम् इत्याकलय्यनियतं मणिपादुके त्वं पद्मास्तरं वहसि तत्प्रतिबिम्बलक्षाद। पादार्पणात् प्रथमदो हरिदश्मरम्ये मध्ये तव प्रतिफलन्मणिपादरक्षे मन्ये निदर्शयति रङ्गपतिर्युगान्ते न्यग्रोधपत्रशयितं निजमेव रूपं। यात्रावसानमधिगच्छति रङ्गनाथे विश्राणयस्यनुपदं मणिपादुके त्वं। प्रायः प्रयाणसमये प्रतिबिम्बितानां तीर्थावगाहमपरं त्रिदशेश्वराणाम्। उच्चावचेषु तव रत्नगणेषु मादर्वेधाः प्रयाणसमये प्रतिबिम्बिताङ्गः। आशङ्कते मुरभिदो मणिपादुके त्वामागामिकल्पकमलासनपङ्क्तिगर्भा। आलोकरश्मिनियदां मणिपादुके त्वामारुह्य सञ्चरति रङ्गपदौ सलीलम्। अन्तःपुरेषु युगपत्सुदृशो भजन्ते डोलाधिरोहणरसं त्वयि बिम्बिताङ्ग्यः। कालेषु राघवपदावनि भक्तिनम्रकार्याणि देवि भरदो विनिवेदयंस्ते। त्वद्रत्नबिम्बततयापि मुहुस्वकीयां राजासनस्थितिमवेक्ष्य भृशं ललज्जे। प्रत्यागते विजयिनि प्रथमे रघूणां विन्यस्यति त्वयि पदं मणिपादरक्षे। रत्नौकबिम्बितनिशाचरवानरां त्वां पूर्वक्षणस्तमिव पुष्पकमन्वपश्यन्। वैयाकुलीं शमयितुं जगदो वहन्त्या रक्षाधुरां रघुधुरन्धरपादरक्षे। प्राज्यं यशः प्रचुरचामरबिम्बलक्षात् प्रायस्त्वया कबलितं प्रतिभूपतीनां। मालिनी
प्रतिदिशमुपयादे देवि यत्रोत्सवार्थं त्वयि विहरणकाले बिम्बिदे जीवलोके वहसि मणिगणैस्त्वं पादुके रङ्गभर्तुः कबलितसकलार्थां काञ्चिदन्यामवस्थाम् भगवति गरुडस्थे वाहनस्थाः सुरेन्द्रास्त्वयि विनिहितपादे भूमिमेवाश्रयन्ति तदपि चरणरक्षे रत्नजाले त्वदीये प्रतिफलितनिजाङ्गास्तुल्यवाहा भवन्ति मन्दाक्रान्ता स्वच्छकारां सुरयुवतयः स्वप्रदिच्छन्दलक्षाद्गाहन्ते त्वां प्रणतिसमये पादुके साभिमानाः स्त्रीरत्नानां परिभवविखौ सृष्टिमात्रेण दक्षां नीचैकर्तुं नरसखमुनेरुर्वशीमूरुजादाम् स्वेच्छाकेलिप्रियसहचरीं स्वच्छरत्नाभिरामां स्थाने स्थाने निहितचरणो निर्विशन् रङ्गनाथः सञ्चारन्ते सह कमलया शेषशय्याधिरूढस्त्यक्त्वापि त्वां त्यजति न पुनः स्वप्रदिच्छन्दलक्षात् त्वामेवैकामधिगतवधः केलिसञ्चारकाले पार्श्वे स्थित्वा विनिहितदृशोः पादुके नन्यलक्ष्यं त्वद्रत्नेषु प्रतिफलितयोर्नित्यलक्ष्यप्रसादा पद्मा भूम्योर्दिशति भवती पादसेवां मुरारेः एकामेघ किल निरविशत्पादुके द्वारकायां क्रीडायोगीकृतबहुतनुषोडशस्त्रीसहस्रे शुद्धे देवि त्वदुपनिहिते बिम्बितो रत्नजाले भुङ्क्ते नित्यं स खलु भवतीं भूमिकानां सहस्रैः आर्य हरिपदनखेषु भवती प्रतिफलति तवैस्तदाभिरत्नेषु उचितामिधः पदावनिबिम्बप्रतिबिम्बदा युवयोः इति कवितार्किकः सिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे बिम्बप्रतिबिम्बपद्धतिरेकविंशी। ॐ